श्रीकृष्णकवचं प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्षे श्रीकीर्तिविजयप्रदं कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलाकुञ्चितकुन्तलं बर्हिः पिञ्चलसन्मौलिं शरच्चन्द्रनिबाणनं राजीवलोचनं राजद्वेणुनाभूषि तादरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभाहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भूयुग्मं नन्दनन्दनः नयनो पूतनाहन्ता नासां शकटमर्दनः यमनार्जुनहत्कर्णौ कपोलो नगमर्दनः दन्तान् गोपालकः पातु जिह्नां ह्यङ्गवीनधृत् औष्ठं धेनुकजित् पायादधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कच्छोदन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपते पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जगनं शिशुपालः उरु पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्गे प्रपदे भूमिभारक्यत् चरणो यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापयान् जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् इति श्रीकृष्णकवचम्।